श्री परमात्मने नमः अथ चतुर्दशोऽध्यायः श्रीभगवानुवाच परं भूयः प्रवक्ष्या ज्ञानमुत्तमम् यज्ञात्वा मुनयः सर्वे परां सिद्धिमितो गता इदम् ज्ञानमुपाश्रित्य मम साधर्म्यमागता सर्वेऽपि नोपजायन्ते प्रलये न विदन्ति च मम यो निर्महद्ब्रह्म तस्मिन् गर्भम् दधाम्यहम् सम्भवः सर्वभूतानाम् ततो भवति भारत सर्वयो निशुकौन्तेयमूर्तयः सम्भवन्ति याः तासाम् ब्रह्म महद्यो निरहम्ब्रीजप्रदत्पिता स त्वम् रजस्तम इति गुणाः प्रकृतिसम्भवा निबध्नन्ति महाबाहो देहे देहि नमव्ययम् तत्र सत्त्वम् प्रकाशकमनामयम् सुखसङ्गेन बध्नातिज्ञानसङ्गेन चानघ रजोरागात्मकम् विद्धि तृष्णासङ्गसमुद्भवम् तन्निबध्नाति कर्मसंगेन देहिनम् तमस्त्वज्ञानजम् विद्धि मोहनम् सर्वदेहिना प्रमादालस्य निद्राभिस्तन्निबध्नाति भारत सत्त्वम् सुखे सञ्जयति रजः कर्मणि भारत वृत्यतु तमः प्रमादे सञ्जयत्युत रजस्तमश्चाभिभूय सत्त्वम् भवति भारत रजः सत्त्वम् तमश्चैव तमः सत्त्वम् रजस्तथा सर्वद्वारेषु देहेऽस्मिन् प्रकाश उपजायते यदा तदा विद्याद्विवृद्धम् सत्त्वमित्वित लोभः प्रवृत्तिरारम्भः कर्मणामशमः सुहा रजस्येतानि जायन्ते विवृद्धे भरदर्षभ अप्रकाशो प्रवृत्तिश्च प्रमादो मोह एव च तमस्ेता विवृद्धे कु यदा सत्वे प्रवृद्धे तो प्रलय जाति तदोत्मदा लोकान्मला प्रतिप्यते रजसी प्रलय गर्म संगिषु जायते तथा प्रलीनस्तमसि मूढयो निषुजायते कर्मणः सुकृतस्याहु सात्विकम् निर्मलम् फलम् रजसः सुफलम् दुःखम् अज्ञानम् तमसः फलम् सत्त्वात् सञ्जायते ज्ञानम् रजसो लोभ एव प्रमादमोहौ तमसो भवतो ज्ञानमेव च ऊर्ध्वम् गच्छन्ति सत्त्वस्था मध्ये तिष्ठन्ति राजसाः जघन्यगुणवृत्तिस्था अधो गच्छन्ति तामसाः नान्यम् गुणेभ्यः कर्तारम् यदा द्रष्टानुपश्यति गुणेभ्यश्च परम् वेत्ति महद्भावम् सोऽधिगच्छति गुणानेतानधीत्यत्रीन् देही देहसमुद्भवान् मृतमश्नुते अर्जुन उवाच कैर्लिङ्गैस्त्रीन् गुणानेतानधीतो भवति प्रभो माचारकथम् चैतां स्त्रीगुणानधिवर्तते श्रीभगवानुवाच प्रकाशम् च प्रवृत्तिम् च मोहमेव च पाण्डव न द्वेष्टिसम्प्रवृत्तानि न निवृत्तानि काङ्क्षति उदासीनवदासीनो गुणैर्यो न विचाल्यते गुणावर्तन्त इत्येव योगतिष्ठतिनेङ्गले समदुःखसुखस्वस्थ समलोष्टाश्मकाञ्चनः तुल्यप्रियाप्रियो धीरस्तुल्यनिन्दात्मसंस्तुतिः मानापमानयोस्तुल्यस्तुल्यो मित्रारिपक्षयोः सर्वारम्भपरित्यागी गुणातीतः स उच्यते माम् व्यभिचारेण भक्तियोगेन सेवते सगुणान् समतीत्यैतान् ब्रह्मभूयाय कल्पते ब्रह्मणो हि प्रतिष्ठाहम् अमृतस्याव्ययस्य च शाश्वतस्य च धर्मस्य सुखस्यैकान्तिकस्य च हरि ओम् तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायाम् योगशास्त्रे श्रीकृष्णार्जुनसंवादे गुणत्रयविभागयोगो नाम चतुर्दशोऽध्यायः श्रीकृष्णार्पणमस्तु हरे नमः हरे नमः हरे नमः